भारतस्य संविधानं। वयं भारतस्य जना भारतं सम्पूर्ण प्रभुत्व सम्पन्नं समाजवादिनं सम्प्रदाय निरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकाश्च सामाजिकं आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठा अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य।